वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृताचार्यः अस्मि। अद्य लघुमञ्जूषायां धात्वर्थनिरूपणे षष्ठः पाठ्यांशः मया अध्याप्यते। अयं षष्ठः पाठ्यांशः लघुमञ्जूषायां भावनाफलयोः एकनिष्ठत्वाच्च इति वाक्यमारभ्य सकर्मकत्वमित्यपास्तम् इति वाक्यपर्यन्तं यः भागः वर्तते ग्रन्थे सः भागः अद्य मया पाठ्यांशरूपेण स्वीकृतः, सः अध्याप्यते। अस्मिन् पाठे एते मुख्याः अंशाः वर्तन्ते। अस्ति आदौ भावनाफलयोः एकनिष्ठत्वात् गच्छत्यादाविव न भावनायाः स्पष्टप्रतीतिः। घटो भवति इत्यादौ उत्पत्त्यनुकूलो व्यापारो भवतेरर्थः स व्यापारश्च साध्यत्वेन अभिधीयमाना आश्रयतैव। ज्ञानं ब्रह्मेत्यत्र ज्ञानमिति भावेल्युटु साध्यावस्थापन्नं ज्ञानं धात्वर्थः वृत्त्यभिव्यक्तचैतन्ये पौर्वापर्यारोपेण चैतन्यस्य क्रियात्वं व्यापार विधिकरण फलवाचकत्वं सकर्मकत्वं व्यापार समानाधिकरण फलवाचकत्वं अकर्मकत्वं यद्वा व्यापार विधिकरण फलवाचकत्वाभावः अकर्मकत्वं अतः क्वचित् फलांशाभावात् अकर्मकत्वं एवञ्च अस्त्यादौ केवलसत्ताद्येव अर्थः स च व्यापारः। यद्धातूच्चारणे कर्माकांक्षा नियता स सकर्मकः इति खण्डदेवमतम्। तादृशखण्डदेवमतनिराकरणम् एवं क्रियते। गच्छा इत्यादिषु कर्माकांक्षायाः अभावात् गमेः सकर्मकत्वा अनापत्तिः दोषः। अकर्मकभिन्नत्वं सकर्मकत्वम् इत्यपि वक्तुं नैव शक्यते। सकर्मकाणाम् अर्धान्तरे अकर्मकत्वेन असम्भवापत्तेः। एतेन सकर्मकधात्वन्यतमत्वं सकर्मकत्वम् इत्यपि न। नदी वहति इत्यत्रापि वहतेः सकर्मकत्वापत्तेः इति एते मुख्याः अंशाः अस्मिन् पाठ्यभागे वर्तन्ते। इदानीम् अस्य पाठ्यांशस्य उपोद्घातः संक्षेपेण मया उच्यते भवतां सर्वेषां सौकर्याय। इतः प्राक् पाठ्यांशे अस्ति आदौ भावना धातोरर्थः इति प्रतिपादितम्। तत्र अस्त्यादौ अकर्मकधातौ यदि भावना धातुना प्रतीयते तर्हि गच्छत्यादाविव कुतः स्पष्टतः न प्रतीयते। गच्छत्यादौ उत्तरदेशसंयोगः फलम् उत्तरदेशसंयोगानुकूलव्यापारः व्यापारः इति भेदेन स्पष्टतया व्यापारः प्रतीयते, भावना प्रतीयते। अस्त्यादौ तथा कुतो न प्रतीयते इत्युक्तौ अस्त्यादौ भावनाफलयोः एकनिष्ठत्वात् गच्छत्यादाविव भावनायाः स्पष्टतया प्रतीतिः नास्ति इति मन्तव्यम्। घटो भवति घटः उत्पद्यते
यदि इति यद्यर्थः तदानीं भवतेः नाम भूधातोः उत्पत्त्यनुकूलो व्यापारः अर्थः। स च व्यापारः साध्यत्वेन अभिधीयमाना आश्रयता एव। नाम उत्पत्त्यनुकूल व्यापारः कः इत्युक्तौ आश्रयता। ज्ञानं ब्रह्म इत्यत्र ज्ञानम् इत्यत्र ज्ञाधातुः तस्मात् ल्युट्प्रत्ययः कृत्प्रत्ययः ज्ञानम् इति रूपम्। तत्र ल्युट्प्रत्ययः भावार्थकः। तत्र ल्युट्प्रत्ययेन प्रतीयमानः भावः सिद्धरूपः प्रतीयते। साध्यावस्थापन्नं यत् ज्ञानं तत्तु धातुना प्रतीयते। तत्र ब्रह्मस्वरूपस्य ज्ञानस्य कथं क्रियारूपत्वम् इति शंका उदेति। तत्र इदं समाधानं वृत्त्यभिव्यक्तचैतन्ये पौर्वापर्यारूपेण चैतन्यस्य क्रियात्वम् अभ्युपगम्यते इति। तत्र सकर्मकत्वं नाम किम् अकर्मकत्वं नाम किम् इति इदानीं प्रतिपाद्यते। व्यापार व्यधिकरण फलवाचकत्वं सकर्मकत्वम्। उदाहरणार्थं पचि धातुः। तत्र पच धातोः विक्लित्यनुकूल व्यापारः अर्थः। तत्र विक्लित्तिः तण्डुले वर्तते फलं, तदनुकूल व्यापारः चैत्रे वर्तते। अतः फलव्यापारयोः वैयधिकरण्यं वर्तते। अतः व्यापार व्यधिकरण फलवाचकत्वात् धातोः सकर्मकत्वम्। व्यापार समानाधिकरण फलवाचकत्वम् अकर्मकत्वम्। यथा भूधातुः तत्र उत्पत्तिः फलं, तस्यैव फलस्य भाव्यत्वेन विवक्षायां सैव उत्पत्तिः क्रियारूपेण भासते। तत्र उत्पत्तेः तदनुकूल व्यापारस्य च एकाधिकरण वृत्तित्वात् धातोः अकर्मकत्वम्। एवं असधातोः सत्ता अर्थः। तादृश सत्ता फलरूपा तस्या एव सत्तायाः क्रियात्वमपि अंगीकृतं। तत्र पौर्वापर्यारूपेण इतः प्राक् मया स्पष्टतया उक्तम्। अतः तत्र फलस्य व्यापारस्य च एकाधिकरणवृत्तित्वात् धातोः अकर्मकत्वम्। एतावत्पर्यन्तम् अकर्मकत्वं नाम किम् इति मया प्रतिपादितं। व्यापार समानाधिकरण फलवाचकत्वम् अकर्मकत्वम् इति। यद्वा इत्यनेन अन्यः पक्षः अत्र उत्थाप्यते। भवद्भिः सकर्मकत्वं किमुक्तं? व्यापार व्यधिकरण फलवाचकत्वं सकर्मकत्वम् इत्युक्तं। तादृश व्यापार व्यधिकरण फलवाचकत्वाभाव एव अकर्मकत्वम्। अतः क्वचित् फलांशाभावात् अकर्मकत्वं सिद्धं भवति। एवञ्च अस्त्यादौ केवल सत्ताद्येव अर्थः, स च व्यापारः। तत्र सत्ता धातोः अर्थः स च व्यापारात्मकः, फलं तु धातोः नैव अर्थः। इदानीं व्यापार समानाधिकरण फलवाचकत्वम् अकर्मकत्वम् इति यदि भवद्भिरुच्यते तर्हि फलवाचकत्वाभावात् धातोः अकर्मकत्वं
न घटेत। अतः यद्वा इत्यनेन यदुक्तं व्यापारव्यतिकरणफलवाचकत्वाभावः अकर्मकत्वम् इत्युक्तम्। अत्र फलवाचकत्वमेव नास्ति, अतः व्यापारव्यतिकरणफलवाचकत्वं सुतरां नास्ति। एवञ्च व्यापारव्यतिकरणफलवाचकत्वाभावरूप अकर्मकत्वम् अस्त्यादौ सिद्धं भवति। इतः अनन्तरं खण्डदेवमतम् अत्र प्रदर्शितं वर्तते ग्रन्थे। यद्धातु उच्चारणे कर्माकाङ्क्षा नीता भवति सः धातुः सकर्मकः इति। पश्यन्तु, पच धातु उच्चारणे पचति इत्युक्तौ किं पचति? एवं रीत्या कर्माकाङ्क्षा नियता वर्तते। अतः पच धातु उच्चारणे कर्माकाङ्क्षायाः नेतत्वात् पच धातुः सकर्मकः। एवमेव गच्छति इत्युक्तौ गमुल धातु उच्चारणे कं प्रति गच्छति इति कर्माकाङ्क्षा नेता वर्तते। अतः सः गमुल धातुः सकर्मकः। इदं खण्डदेवाचार्याणां मतं। परन्तु एतादृशं सकर्मकत्वं नैव अङ्गीकर्तुं शक्यते इति निराकृतं नागेशोपाध्यायेन। कथमित्युक्तौ गमुल धातुः सकर्मकः इति सर्वेषां समतोऽयं विषयः। इदानीं गच्छ इति प्रयोगे, नाम त्वं गच्छ इति प्रयोगे कर्माकाङ्क्षा नास्ति। एवञ्च कर्माकाङ्क्षायाः अभावात् गमेः सकर्मकत्वं न स्यात्। अतः एवं रीत्या सकर्मकत्वं नैव वक्तुं शक्यते। एवम् अपरं मतं वर्तते अकर्मकभिन्नत्वं सकर्मकत्वम् इति। तत्र असधातुः वर्तते। व्यापारसमानाधिकरणफलवाचकत्वात् असधातुः अकर्मकः, एवं भूधातुः अकर्मकः। तादृश अकर्मकभिन्नत्वं पचिधातुः वर्तते इति कृत्वा पचिः सकर्मकः। एवं तादृश अकर्मकभिन्नत्वं गमुलधातोः वर्तते इति कृत्वा गमिः सकर्मकः इति अन्यः पक्षः। परन्तु अयमपि पक्षः नैव स्वीकर्तुं शक्यते। सकर्मकाणाम् अर्धान्तरे अकर्मकत्वेन असम्भवापत्तेः। सः सकर्मकधातुरेव भवति, अर्धान्तरे अकर्मकोऽपि भवति। तादृशस्थले असम्भवः दोषः इति तत् पाठ्यांश विवरणसन्दर्भे अहं स्पष्टीकरोमि। एतेन सकर्मकधात्वन्यतमत्वं सकर्मकत्वम् इत्यपि वक्तुं नैव शक्यते। नदी वहति इत्यत्रापि वहतेः सकर्मकत्वापत्तेः इति एते विषयाः उपोद्घाते मया स्पष्टीकृताः वर्तन्ते। एतेषां विषयाणाम् इतोपि स्पष्टता तत्तदंशनिरूपणसन्दर्भे आगच्छति। अस्त्यादेः अकर्मकस्य भावनावाचकत्वम् अथवा व्यापारवाचकत्वम् अङ्गीकृतम्। तर्हि पच्यादौ यथा भावनायाः स्पष्टतः प्रतीतिः वर्तते, एवम् अस्त्यादौ भावनायाः स्पष्टतः प्रतीतिः कुतो नास्ति इति प्रश्नः वर्तते। तत्र इदं समाधानं पत्यादौ भावनाफलयोः भिन्न भिन्न पदार्थनिष्ठत्वं वर्तते। अस्त्यादौ तु भावनाफलयोः एकनिष्ठत्वं वर्तते। अयमेव भेदः। पश्यन्तु, पत्यादौ विक्लित्तिः फलं तण्डुले वर्तते, तदनुकूलफूत्कारादिव्यापारः चैत्रे वर्तते। अतः भिन्नव्यक्तिवृत्तित्वं, भिन्नपदार्थनिष्ठत्वं भावनाफलयोः पच्यादौ।
अस्त्यादौ तु भावनाफलयोः एकनिष्ठत्वं वर्तते। तत्र उत्पत्तिः फलम् अथवा सत्ताफलं सत्तैव व्यापारः। एकनिष्ठत्वात् भावनाफलयोः गच्छत्यादाविव तत्र भावनायाः स्पष्टतः प्रतीतिः नास्ति। तर्हि कुतः व्यापारवाचित्वम् आश्रयणीयम् अस्त्यादेः इत्युक्तौ अवश्यम् आश्रयणीयम्। तत्र आसन्न विनाशं कञ्चित् उद्दिश्य किं करोति इति प्रश्ने अस्तीति उत्तरं लोके दृश्यते। अस्ति नाम प्राणेन अस्तीति तस्य अर्थः। अतः तत्र किं करोति इति प्रश्ने अस्ति इत्युत्तरस्य दृष्टत्वात् असधातोः व्यापारवाचित्वम् अस्ति इत्येव वक्तव्यम्। अन्यत्र नाम आसन्न विनाश स्थल भिन्नस्थले सुस्थतया निश्चिते किं करोति इति प्रश्नः पाकादिगोचर एवेति निर्णयात् अस्ति इति उत्तरं नैव भवति इति अस्माभिः मन्तव्यम्। अस्त्यादेः क्रियावाचित्वाङ्गीकारादेव व्यत्यनुषते इत्यत्र कर्तरि कर्मव्यतिहारे इति सूत्रेण कर्तरि आत्मनेपदस्य प्रवृत्तिः भवति। कर्तरि कर्मव्यतिहारे इति सूत्रस्य अयमर्थः तत्र कर्मपदं क्रियावाचकं व्यतिहारपदं विनिमयवाचकम्। अतः क्रिया विनिमये द्योत्ये कर्तरि आत्मनेपदं स्यात् इति सूत्रस्य अर्थः। व्यतिलुनीते इत्युदाहरणम्। अन्यस्य योग्यं लवनम् अन्यः करोति इति तस्य अर्थः। श्रोत्रस्य योग्यं लवनं ब्राह्मणः करोति इत्यर्थः व्यतिलुनीते इत्यस्य। तत्र क्रिया विनिमयः द्योत्यते। अतः कर्तरि आत्मनेपद सद्भावात् व्यतिलुनीते इति रूपं भवति। एवमेव व्यत्यनुषते इत्यत्रापि व्यत्यनु वि अति अनुपूर्वकात् असधातोः लटि झप्रत्यये नाम कर्तरि कर्मव्यतिहारे इति सूत्रेण कर्तरि आत्मनेपद विधानात् झप्रत्यये तस्य अत्तादेशे शपि शपः लुकि असधातोः अकारस्य लोपे सकारस्य षत्वे व्यत्यनुषते इति रूपं सिद्धं भवति। अत्रापि क्रियाविनिमयः द्योत्यते। तपसे अयोग्याः शूद्राः तपस्विनो भवन्ति इति तस्य प्रयोगस्य अर्थः। एवञ्च अत्र क्रियाविनिमयः द्योत्यते इति कृत्वा एव किल आत्मनेपदं प्रवृत्तम्। क्रिया कदा द्योत्यते? यदि असधातुः क्रियावाचकः स्यात्। अतः अनेन प्रयोगेण अस्त्यादेः क्रियावाचित्वम् अस्ति इति स्पष्टतः अवगम्यते। अतः स्पष्टतया तत्र भावनायाः अप्रतीतावपि अस्त्यादेः अकर्मकस्य भावनावाचकत्वम् अवश्यम् अङ्गीकर्तव्यम्। अस्त्यादेः क्रियावाचित्वम् इतोपि निरूप्यते। घटः उत्पद्यते इत्यर्थे घटो भवति इति प्रयोगः। तत्र भूधातोः उत्पत्त्यनुकूलो व्यापारः अर्थः। उत्पत्तिः फलं तदनुकूल व्यापारः इत्युक्तौ आश्रयतारूपः व्यापारः। व्यापारः इत्युक्तौ आश्रयता इत्यर्थः। तत्र कर्तृनिष्ठा आश्रयता। पश्यन्तु घटो भवति इत्यत्र उत्पत्तिः घटे आश्रयता अपि घटे वर्तते। तादृश
उत्पत्त्यनुकूल आश्रयतारूप व्यापारवत्वं घटे वर्तते। एवञ्च सा च आश्रयता व्यापाररूपा साध्यत्वेन अभिधीयमाना इति भवद्भिः मन्तव्यम्। अत्र अयं प्रश्नः उदेति, अयि भोः आश्रयता साध्यत्वेन कथं प्रतीयते? सा आश्रयता एकरूपा एकविधा, पूर्वापरीभावः तत्र कुत्र अस्ति? तत्र पश्यन्तु, विक्लित्यानुकूल फूत्कारादि व्यापारः तत्र पूर्वापरीभावः वर्तते तस्मिन् व्यापारे। अस्मिन् आश्रयतारूप व्यापारे पूर्वापरीभावः कुत्र वर्तते? पूर्वापरीभावाभावे कथम् आश्रयतायाः क्रियात्वं वक्तुं शक्यते इति प्रश्नः वर्तते। इदं समाधानं पातञ्जलनये सर्वपदार्थानाम् अवस्थादिरूपेण प्रतिक्षणं परिणामः इति। इदं भवद्भिः ज्ञातव्यम्। व्याकरणशास्त्रं पातञ्जलशास्त्रम्, एवमेव योगशास्त्रमपि पातञ्जलशास्त्रं। पतञ्जलिमुनिना प्रणीतं शास्त्रं योगशास्त्रं। तत्र योगशास्त्रे एवं विचारः वर्तते, सर्वेपि पदार्थाः सत्वरजस्तमो गुणात्मकाः, अथवा सत्वरजस्तमो गुणात्मक प्रकृत्या उत्पद्यन्ते। सत्वरजस्तमो गुणानां प्रतिक्षणं परिणामः वर्तते एव। सत्वगुणः परिणामः, सत्वगुणः परिणमते नाम अन्य गुणरूपेण वा परिणमते। एवं रजोगुणः तमोगुणश्च, एते गुणाः परिणामं विना नैव तिष्ठन्ति। अतएव प्रलयकाले सृष्टिः नास्ति, तदानीम् इदानीं तु सत्वगुणः गुणान्तररूपेण इति मया उक्तम्, अथवा तत्तत् पदार्थ देवतारूपेण वा सात्विकप्रधान पदार्थरूपेण वा परिणमते। तत्र प्रलयदशायां सृष्टेरभावात् तत्र परिणामशीलानाम् एतेषां गुणानां कथं परिणामः इति प्रश्ने तत्र शास्त्रे, योगशास्त्रे एवम् उच्यते, सत्वं सत्वाकारेण परिणमते, रजः रज आकारेण परिणमते, तमः तम आकारेण परिणमते। अतः परिणामशीलिनः एते गुणाः। अतः किमुक्तं मंजूषायां सर्वपदार्थानाम् अवस्थादिरूपेण प्रतिक्षणं परिणामः इति। एते घटादि सर्वे पदार्थाः सत्वरजस्तमो गुणात्मकाः। एवञ्च तत्तत् परिणाम विशिष्ट उत्पत्तिः तेषु तेषु पदार्थेषु। उत्पत्तयः अनेका वर्तन्ते। तत्तत् परिणाम विशिष्ट उत्पत्ति निरूपित आश्रयतानाम् अनेकत्वमागतम्। अतः आश्रयतासु पूर्वापरीभूत अवयवकत्वम् अक्षतम्। नाम आश्रयतानां ये अवयवाः वर्तन्ते तेषु पौर्वापर्यमस्ति। एवञ्च यथा सत्तायां कालगत पौर्वापर्यारोपेण क्रियात्वम् उपपादितम्, एवमेव आश्रयतायामपि कालगत पौर्वापर्यारोपेण क्रियात्वम् उपपादयितुं शक्यते एव। यद्वा इत्यादिना अस्त्यादिवाच्य सत्तायाः प्रकारान्तरेण
क्रियात्वम् उपपादितं मंजूषायाम्। यद्वा सत्कार्यवादे कारणात्मना सदेव ब्रह्म यावत् स्थूलरूपं न प्रतिपद्यते तावत् जायते इत्येव उच्यते। तत्र सत्कार्यवादः एवमस्ति। इदानीं सांख्यमतानुरीत्या इदानीम् अत्र विषयः प्रतिपाद्यते। इतः प्राक् योगशास्त्ररीत्या विषयः प्रतिपादितः, इदानीं सांख्यमतरीत्या विषयः प्रतिपाद्यते। सांख्यमते एवमस्ति, मृदा घटः उत्पद्यते इति अस्माभिः उच्यते। तत्र सांख्या एवं वदन्ति, मृदि घटः सूक्ष्मरूपेण वर्तते, स एव घटः तत्तत् सामग्र्या उद्भूतः इति तैरुच्यते। एवञ्च सत्कार्यवादे अयं प्रपञ्चः सर्वोऽपि ब्रह्मणि सूक्ष्मरूपतया वर्तते, तदेव कारणस्वरूपं सद्रूपं ब्रह्म यावत् स्थूलप्रपञ्चरूपेण न प्रतिपद्यते तावत् जायते इति प्रथमभावविकारः तत्र उच्यते। जायते अस्ति इत्यादि रीत्या षड्भावविकाराः अस्माभिरुक्ता किल। अयं जायते इति भावविकारः तावत्पर्यन्तं वर्तते यावत्पर्यन्तं सद्रूपं ब्रह्म स्थूलरूपं न प्रतिपद्यते, नाम प्रपञ्चाकारेण न परिणमते, न विवर्तते। यदा स्थूलरूपप्रतिपत्तिः ब्रह्मणः, नाम स्थूलरूपप्रतिपत्तिरेव सत्ता, तादृश स्थूलरूपप्रतिपत्ति सत्तायां तादृश स्थूलरूपप्रतिपत्तिप्रापक व्यापारः आरोप्यते। कुत्र? सत्तायां। तदेव फलं। स्थूलरूपप्रतिपत्तिरेव फलं, सैव सत्ता। तस्यां सत्तायां तादृश स्थूलरूपप्रतिपत्ति प्रापक व्यापारस्य यदि आरोपः, तर्हि तस्याः सत्तायाः क्रियात्वं भवति। नाम सद्रूपं ब्रह्म प्रपञ्चात्मना घटादिना परिणमते, तत्र चैत्रादिनिष्ठव्यापारः तत्र वर्तते इति अस्माभिः मन्तव्यम्। एवञ्च तादृशस्थूलरूपप्रतिपत्तिप्रापकस्य चैत्रादिनिष्ठव्यापारस्य सत्तायाम् आरोपः। वस्तुतः चैत्रादिनिष्ठव्यापारः तस्यां सत्तायां नास्ति, अत एव आरोपः इत्युच्यते। अत एव एतादृश आरोपात् सत्तायाः क्रियात्वं भवति। नाम अस्ति इत्यस्य कोऽर्थः? सत्तां भावयति इत्यर्थः। एतादृशरीत्या सत्कार्यवादम् आश्रित्य अस्त्यादिवाच्य सत्तायाः क्रियात्वम् उपपादयितुं शक्यते। ज्ञानं ब्रह्मे इत्यत्र ज्ञानम् इत्यस्य कोऽर्थः इति इदानीं विव्रियते। तत्र ज्ञाधातोः भावार्थे ल्युट्प्रत्यये अनादेशे ज्ञानमिति भवति। सत्यं ज्ञानमनन्तं ब्रह्म इति श्रुतिवाक्ये ज्ञानस्वरूपं ब्रह्म इति प्रतिपादितं। ज्ञानाश्रयः ब्रह्म इति न, ज्ञानस्वरूपं ब्रह्म इति। इदं ब्रह्मणः स्वरूपलक्षणमिति अद्वैतिनः वदन्ति। तटस्थलक्षणं नास्ति, ब्रह्मणः स्वरूपलक्षणमिति। तत्र ज्ञाधातोः ज्ञानमर्थः साध्यावस्थापन्नं
ज्ञानं धातोः अर्थः। सिद्धावस्थापन्नं ज्ञानं तु ल्युट् प्रत्ययस्य अर्थः। ज्ञानञ्च अत्र नाम धात्वर्थः ज्ञानं घटं जानाति इत्यादाविव अंतःकरण परिणाम वृत्तिरूपं तु नास्ति। विवरणं मया क्रियते। घटं जानाति इत्यत्र घटज्ञानं जातमित्युक्तौ अंतःकरण परिणामः जातः परिणाम एव वृत्तिः इति। एवं तत्र उच्यते अंतःकरणं घटादिदेशं गत्वा चक्षुरादिन्द्रियद्वारा घटाकारेण परिणमते इति अद्वैतिनः वदन्ति। तादृश अंतःकरण परिणाम एव वृत्तिः। तादृश वृत्तिरूपं ज्ञानं घटं जानाति इत्यादौ। किन्तु ज्ञानं ब्रह्म इत्यत्र तादृश वृत्तिरूपं ज्ञानं नास्ति, किन्तु स्वरूपज्ञानं, ब्रह्मस्वरूपज्ञानं। वृत्त्यभिव्यक्ते वृत्तिधर्माः आरोप्यन्ते। इदानीं मया किमुक्तम्? अंतःकरणं तैजसम् अंतःकरणं चक्षुरादि इन्द्रियद्वारा घटादिदेशं गत्वा घटाकारेण परिणमते। तादृश परिणाम एव वृत्तिः। तस्यां वृत्तौ शुद्धचैतन्यस्य अभिव्यक्तिः। वृत्तिधर्माः आरोप्यन्ते। वृत्तौ जन्यत्वं वर्तते इति कृत्वा जन्यत्वं तत्र प्रतीयते। कुत्र? अभिव्यक्तचैतन्ये। एवमेव वृत्तिधर्माः ये पौर्वापर्यादयः वर्तन्ते तेपि आरोप्यन्ते तस्मिन् शुद्धचैतन्ये। एवञ्च वृत्तिधर्माणां पौर्वापर्यादीनां शुद्धचिति आरोपेण स्वरूपज्ञानस्यापि क्रियात्वं सिद्धं भवति। एवञ्च सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यत्र ज्ञानमित्यत्र धातु उपस्थाप्य क्रियायाः ज्ञानरूप स्वरूपज्ञानस्य क्रियात्वं सिद्धं भवति। स्वरूपज्ञाने क्रियात्वं पुनः उपपाद्यते मया। वृत्तिनिष्ठजन्यत्वमादाय वृत्त्यभिव्यक्तचैतन्ये पौर्वापर्यारोपेण, यतः जन्यपदार्थेष्वेव पौर्वापर्यं, वृत्तिनिष्ठजन्यत्वं वृत्त्यभिव्यक्तचैतन्ये वर्तते। अतः तदादाय पौर्वापर्यम् आरोप्यते तस्मिन् चैतन्ये। अतः तादृश आरोपित पौर्वापर्यविशिष्ट चैतन्य वाचकत्वेन धातोः ज्ञाधातोः जानातेः धातुत्वं सम्पाद्यम्। एवञ्च अत्र काचन शङ्का आगता। अयुभोः स्वरूपज्ञानमिदम् अखण्डस्वरूपं नित्यस्वरूपम्, अत्र अवयवान् सन्ति, पूर्वापरीभूत अवयवान् सन्ति, निरवयवः। एवञ्च पूर्वापरीभूत अवयवकत्वेन अभानात् कथं तत्प्रकृतेः जानातेः धातुत्वं भवति इति काचन शङ्का आगता। सा च शङ्का निरस्ता। यतः स्वरूपज्ञाने पौर्वापर्यं स्वभावसिद्धं सहजसिद्धं पौर्वापर्यम् अस्माभिरपि नैव उच्यते। यतः अखण्डस्वरूपं तज्ज्ञानं। परन्तु इदं स्वरूपज्ञानं शुद्धचैतन्यं वृत्तौ अभिव्यक्तं। वृत्तिधर्माः यतः इदं चैतन्यं वृत्तौ अभिव्यक्तमिति कृत्वा वृत्तिधर्माः अभिव्यक्ते आपाद्यन्ते।
तत्र एकम् उदाहरणं पश्यन्तु। दर्पणे मुखम् अभिव्यज्यते, दर्पणे मुखस्य प्रतिबिम्बः अस्ति। तादृश प्रतिबिम्बभूते मुखे दर्पणधर्माः आरोप्यन्ते। दर्पणे यदि मालिन्यं भवति तर्हि प्रतिबिम्बेपि मालिन्यं दृश्यते। एवमेव दर्पणस्थानीया अत्र वृत्तिः। तत्र मुखस्थानीयम् अत्र चैतन्यं, तत्र मुखस्य प्रतिबिम्बः, अत्र शुद्धचैतन्यस्य प्रतिबिम्बः। अतः प्रतिबिम्बिते चैतन्ये वृत्तिधर्माः आरोप्यन्ते। वृत्तौ जन्यत्वमस्ति, अतः जन्यत्वम् अभिव्यक्तचैतन्येपि आरोप्यते। जन्यत्वात् वृत्तौ पौर्वापर्यमस्ति, वृत्तिगतं पौर्वापर्यम् अभिव्यक्तचैतन्येपि आरोप्यते। एवञ्च पौर्वापर्यविशिष्टत्वेन स्वरूपज्ञानस्यापि क्रियात्वं सिद्धं भवति। अतः स्वरूपज्ञानस्य अखण्डत्वेन नित्यत्वेन च पूर्वापरीभूतावयवकत्वेन अभानात् कथं तत्प्रकृतेः धातुत्वमिति शङ्का निरस्ता। ब्रह्मणि पौर्वापर्यस्य आरोपः इति कुतः वक्तव्यम् इत्युक्तौ तत्र ब्रह्मणः निर्विकारत्वश्रुतिः अस्ति, निर्धर्मकत्वश्रुतिः अस्ति। एकमेवाद्वितीयं ब्रह्म इत्यादि श्रुतयः वर्तन्ते। ताभिः श्रुतिभिः ब्रह्मणि आरोपितत्वमेव उचितम्। शुद्धचित्तस्य तु परिव्राजः सन्यासिनः अन्यत्रैव अत्रापि नेह नानास्ति किंचन इति निषेधवाक्यसहकारेण अखण्डार्थबोधः भवति। एवञ्च एतादृश रीत्या स्वरूपज्ञाने क्रियात्वं सिद्धं भवति इति न काप्यनुपपत्तिः। व्यापार विधिकरण फलवाचकत्वं सकर्मकत्वं यथा पत्यादीनां। तत्र फलं विक्लित्तिः तण्डुले वर्तते, तदनुकूल फूत्कारादि व्यापारः चैत्रे वर्तते। अतः तस्य धातोः सकर्मकत्वं व्यापार समानाधिकरण फलवाचकत्वं अकर्मकत्वं यथा अस्त्यादीनां। तत्र सत्ता फलं सत्तायां क्रियात्वारोपात् सत्तेव क्रिया उभयोरपि एकनिष्ठत्वात् व्यापार समानाधिकरण फलवाचकत्वेन धातोः अकर्मकत्वम्। अयमेकः परिष्कारः। यद्वा व्यापार व्यधिकरण फलवाचकत्वाभावः अकर्मकत्वम् इति अपरः परिष्कारः। स च क्वचित् सामानाधिकरण्यात् भवति यथा उत्तिष्ठति इति। तत्र स्थाधातोः फलव्यापार उभयवाचित्वेपि तयोः एकाधिकरणवृत्तित्वात् अकर्मकत्वं भवति। तत्र फलं व्यापार विधिकरणं न भवति, व्यापार समानाधिकरणमेव भवति। अतः विधिकरणत्वाभाव प्रयुक्तः फलवाचकत्वाभावः, अर्थात् व्यापार विधिकरण फलवाचकत्वं तत्र नास्ति इति तत्र समन्वयः भवति। अत्र इयं शङ्का उदेति, अयोः स्थाधातोः केवल फलवाचित्वमेव अस्तु, कुतः व्यापारवाचित्वम् अङ्गीकर्तव्यम् इति। अत्रेदं समाधानं पश्यन्तु। उत्तिष्ठति इत्यत्र ऊर्ध्वदेशसंयोगः फलं, तस्य फलस्य इदानीमपि वर्तमानता दशायां धात्वर्थस्य भूतत्वाभावात् गत्यर्थाकर्मके इत्यादिना कर्तरिक्तः न स्यात्। उत्थितः इति प्रयोगः
न स्यात्। अस्मन्मते तु नाम ऊर्ध्वदेशसंयोगः फलं तदनुकूलव्यापारोऽपि धात्वर्थः इत्युक्तत्वात् ऊर्ध्वदेशसंयोगरूपफलस्य सद्भावेऽपि ऊर्ध्वदेशसंयोगानुकूलव्यापारस्य अतीतत्वात् तप्रत्ययः सिद्धो भवति। अतः अकर्मकस्थाधातोः केवलफलवाचित्वं नैव वक्तव्यं किन्तु व्यापारवाचित्वमपि अवश्यं वक्तव्यम्। इदानीं यद्वा इत्यनेन व्यापारव्यधिकरणफलवाचकत्वाभावः अकर्मकत्वम् इति उपपादितम्। व्यापारसमानाधिकरणफलवाचकत्वम् अकर्मकत्वम् इति प्रथमतया यः पक्षः प्रदर्शितः सः पक्षः नैव स्वीकर्तव्यः, तस्मिन् पक्षे दोषः इदानीम् उच्यते। तत्र क्वचित् फलांशाभावात् धातोः अकर्मकत्वं स्वीक्रियते। अस्त्यादौ केवल सत् एव अर्थः स च व्यापारात्मकः इति इतः प्राक् निरूपितं वर्तते। अस्तीत्युत्पन्नस्य सत्वस्य अवधारणम् इति निरुक्तवाक्यस्य अयमर्थः उत्पन्नस्य सत्वस्य द्रव्यस्य स्वरूपधारणरूपां सत्ताम् अस्तीति आचष्टे इति। एवञ्च किमागतं? केवलसत्ता अर्थः स च व्यापारः। एवञ्च इदानीं व्यापारसमानाधिकरणफलवाचकत्वम् अकर्मकत्वम् इति यद्युच्यते तस्य अकर्मकत्वस्य तत्र अव्याप्तिः स्यात् फलवाचकत्वस्य एव अभावात्। यदि व्यापारव्यधिकरणफलवाचकत्वाभावः अकर्मकत्वम् इति उच्यते तदानीं तत्र न दोषः, व्यापारव्यधिकरणफलवाचकत्वं तत्र नास्ति इति कृत्वा तत्र अकर्मकत्वस्य समन्वयः भवति। तत्र सत्तायाः क्रियात्वं सत्कार्यवादमाश्रित्य कालगतपौर्वापर्यारूपेण सत्तायाः क्रियात्वम् इतः प्रागेव उपपादितं, तत् अवश्यं स्मर्तव्यम्। अत्र सकर्मकत्वविषये खण्डदेवाचार्यैः एवम् उक्तं, यद्धातूच्चारणे कर्माकाङ्क्षा नियता भवति स सकर्मकः इति। पत्यादिधातूच्चारणे तण्डुलादि कर्माकाङ्क्षा नियता भवति, अतः पत्यादिः सकर्मकः। अस्त्यादिधातूच्चारणे कर्माकाङ्क्षाया एव अभावात् न तेषां सकर्मकत्वं किन्तु अकर्मकत्वमेव इति खण्डदेवाचार्याणां मतं। परन्तु तन्मतं निराकृतं नागेशेन। पश्यन्तु, त्वं गच्छ इति वाक्यमस्ति, तत्र कर्माकाङ्क्षा नास्ति। कुत्र गन्तव्यम् इत्येव आकाङ्क्षा अस्ति, कर्मणः आकाङ्क्षा नास्ति। अतः गमेः सकर्मकत्वानापत्तिः दोषः। क्वा इत्येव हि तत्र आकाङ्क्षा। अतः यद्धातूच्चारणे कर्माकाङ्क्षा नियता स सकर्मकः इति नैव वक्तव्यम्। इदानीं नैयायिकमतं निराक्रियते। नैयायिकैः अकर्मकधातुभिन्नत्वं सकर्मकत्वम् इत्युपपादितं। पच्यादिषु अस्त्याद्यकर्मकधातुभिन्नत्वस्य सत्वात् तत्र सकर्मकत्वं भवति। अकर्मकधातुभिन्नत्वम् अकर्मकधातुषु अस्त्यादिषु नास्ति इति कृत्वा तत्र सकर्मकत्वं न भवति। एवञ्च अकर्मकधातुभिन्नत्वं सकर्मकत्वम् इति नैयायिकानां परिष्कारः, परन्तु सोऽपि पक्षः निराकृतः नागेशेन। सकर्मकाणाम् अर्धान्तरे अकर्मकत्वेन असम्भवापत्तेः इति। पश्यन्तु, नदी वहति इत्यत्र वहतेः अकर्मकत्वं वर्तते। तद्भिन्नत्वस्य स्वस्मिन् वहधातौ असत्वात् भृत्यो भारं वहति इत्यत्र सकर्मकत्वानापत्तिः दोषः। अतः अकर्मकधातुभिन्नत्वं सकर्मकत्वमिति नैव वक्तव्यम्। सकर्मकधात्वन्यतमत्वं सकर्मकत्वम् इति अपरः परिष्कारः। तथा हि सकर्मकत्वेन अभिमताः यावन्तो धातवः तान् एकत्र क्रोडीकृत्य तावदन्यतमत्वं सकर्मकत्वम् इत्युच्यते। तावदन्यतमत्वं पत्यादिषु वर्तते, तावदन्यतमत्वम् अस्त्यादिषु न वर्तते इति कृत्वा तत्र सकर्मकत्वं नास्ति।
परन्तु एवमपि नैव वक्तुं शक्यते। पश्यन्तु, भृत्यो भारं वहति इत्यादि अनुरोधेन वहतेः सकर्मकमध्ये प्रवेशः आवश्यकः। एवञ्च सकर्मकधात्वन्यतमत्वस्य सद्भावात् नदी वहति इत्यत्रापि वहतेः सकर्मकत्वापत्तिः दोषः। अतः सकर्मकत्वम् इत्युक्तौ नागेशोक्तकल्प एव स्वीकर्तव्यः इति भवद्भिः अस्मिन् विषये सम्यक् ज्ञातव्यम्।